प्रज्ञान गण प्रत्यगद्रो ब्रह्मैवाहमस्मि अहं पदार्थरहितः श्री ब्रह्म विद्या गुरु विष्णु सूर्यं श्री याज्ञवल्क्यं जनकं सुखं च शान्तिपमीशं कृष्णं च अर्जुनं सहितं उद्धवं च नमो नमः भक्तजन कल्पवृक्षं सितजन पक्षपातं श्री ब्रह्मानंद स्वामीजीं अस्मद्गुरु नमाम्यहम् सर्वदोष निवारकं सद्भक्त जन कल्पकं श्रीरामानंदावधूतं सर्वदा प्रणमाम्यहम् सद्भक्त जन रंजकं समस्त पाप भंजकं कबीरदासा सद्गुरुं सद्भक्ता प्रणमाम्यहम् निर्विकारं निरंजनं भवबंध विमोचनं नमस्कारं करोम्यहं भीमनाद्या निरन्तरं श्रीधर स्वामिनं नित्यं बोधाकारणमव्ययम् भावातीतं अहं वंदे सुखज्ञानैक निर्मलं वंदारु जनमंदारं वंदेहं तन्निरन्तरं रामनुग वंशजं शुद्धं शिवरामाख्य दीक्षितं यस्य बोधोदया सर्वं ब्रह्मैवेश्य न गम्यते शिवरामे विधिख्यातं तदुदैवभवमुपास्महे कामादिरिभान्तारं कारुण्यामृतसागरं कंबलूरपरावाद्य ध्यानं वन्देद्यं मद्गुरुं श्रीमत्परशुरामान्वयात्तु चन्द्रं मनोरमं नित्यानन्दम् अहं वन्दे सीतारामा गुरुं परम् श्रीमत्कारुणिकं महागुणनिधिं पूर्णप्रभाभासुरं निर्द्वन्द्वं निरपेक्षकामममलं निस्सङ्गमाख्यं विभो नित्यानन्दमयं निरेघमतुलं निर्मुक्तकर्मादिकं श्रीकृष्णाख्य गुरुं भजेऽहमनिशं श्रीचित्तसन्तोषणं नित्यं सान्द्रकृपारसं विरभावाभावमच्युन्नतं द्वन्द्वातीतममत्परं परमकल्याणात्मतत्त्वं विभो ब्रह्मानंदमयं सुबोध निलयं स्वानंद भावं सदा श्रीमद्भागवतान्वयाद्विविलस श्रीकृष्ण चंद्रं भजे श्री भागवत कृष्णदेश शिष्यरत्नं श्री साधूराम महद्गुरुमहत्प्रकाशं श्री पूर्ण बोधोपदेशिक दिव्यमानं श्री मोक्षदायक सद्गुरुं भजामि प्रकृति द्वयराहित्यं अचल बोधकम् अखिल राजय्य माध्यम दीक्षिताता नमाम्यहम् भीमपेल्लि वंश संध्यातं सत्य असत्य निरूपणं चिन्नयार्या प्रविख्यातं देशिकेन्द्र नमो नमः नारपुत्र प्रकाशादि वसुमद्रहितं सदा आनंदतीत रूपाय गड्डय देवरां भजे निर्विकाराय नित्याय निर्मलाय निरंजनं घोरकलयिर्याख्याय सद्गुरो प्रणमाम्यहम् पदिपाद सेवायुतं आर्तत्राण सेवासक्तं रामलक्ष्मी नमाम्यहम् दैवाराधन तत्परम् श्री यर्यार्य पदपङ्कज चञ्चरीकं श्री अचल गुरुजि पद विराजमानं श्री मंत्रत्रय प्रसादित दिव्य बोधं श्री शीलं वेंकटदासा सद्गुरुं भजामि अतिभक्ति विख्यातं भक्तानामधरं प्रियं गुरुमाताजी सार्थक्यं सूर्यकान्तं मणिप्रभु श्रीमद्गुरुदयानन्दं कस्तूरि रामायं मयुतं निष्कल्मषानन्द राजयार्या नमाम्यहम् अस्मद्गुरु समारम्भं कृष्ण सान्दीपमध्यमां श्री महाविष्णु पर्यन्तं वन्दे गुरु परम्पराम् जय परम तीर्थम अन्य तीर्थम निरत्यतम सर्वतीर्थमयं देवी श्री गुरु चरणाम्बुजम् ब्रह्मानंदं परम सुखदं केवलं ज्ञानामूर्तिं द्वन्द्वातीतं गगन सदृश्यं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदे साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि ज्ञानं आवाहनं सिंहासनं पाद्यं तदैव च आद्यं आर्यं आचमनीयं च स्नानं కొబ్బరికాయ కొట్టాలి కొబ్బరికాయ కొట్టాలి అట్లా అది పట్టు నాన్న అమ్ముతుంది కింద కొట్టు పడుతుంది ధ్యానం ఆవాహనం సింహాసనం పాద్యం తదైవ చ ఆర్యమాచమనీయం చ స్నానం పంచామృతైః సహ
నేను రేపు అత్తా కొబ్బరికాయలు ఇక్కడ బాగా పెద్ద అది అది కొద్దాలకు చక్కెర ఉన్నది ఇది ఇప్పుడు పంచామృతై సహా శుద్ధోదకం దండ పట్టుకోండి కంకణాలు ఉన్నాయి పుష్పం కొన్ని పూలే స్వర్ణ వినితం గట్టుండి మరి